व्याख्यां मुद्रां करसरशिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैर्निषभत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः सहृदयाः सज्जनाः समेऽपि जिज्ञासवः छात्राः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। भूवादयो धातवः इति सूत्रस्य व्याख्यानं प्रचलति। अत्र क्रियावचनो धातुः इति वार्तिकस्य व्याख्यानं संजातम्। अधुना तत्र प्रश्नः भवति यत् एते ये पचादयः सन्ति ते क्रियावचनाः क्रियां कथयन्ति, एतस्य ज्ञानं कथं भवति, कथं पुनर्ज्ञायते क्रियावचनः पचादयः इति भाष्यकारस्य स्वपक्षतः जिज्ञासा। अर्थात् एते पचादयः शब्दाः क्रियां कथयन्ति, एतस्य ज्ञानम् अस्माभिः कथं क्रियते, कथं पुनर्ज्ञायते क्रियावचनः पचादयः। एतस्य समाधानं भाष्यकारः वदति यद् एतेषां करोति न सामानाधिकरण्यं किं करोति पचति किं करिष्यति पक्षति किम् आकर्षित अपाक्षित। अत्र डुक्रियकरणे करणार्थे तत्र क्री धातुः वर्तते। करणं यत्नः इति कृत्वा यत्नः व्यापारः, अतः क्रिया तत्र क्री धातुः व्यापार सामान्यं बोधयति इति मत्वा एतत् समाधानं भगवता भाष्यकारेण विहितम्। अतः यत् एतेषां करोति न समानाधिकरणं, व्यापारवाचकः यः क्री धातुः तेन सह सामानाधिकरण्यं नाम एकाधिकरणवृत्तित्वम्। यथा किं करोति इति प्रश्ने तत् सामानाधिकरणेनैव पचति इति प्रयोगः भवति। किं करिष्यति भविष्यत्कालमादाय प्रश्नः, पक्षति इति तेन अन्यपक्षत्वेन सामानाधिकरणे। एवं किम् आकर्षीत्, अत्र सामान्य भूतकालस्य परिचयः भवति अनेन। उत्तरं तथैव अपाक्षेत् लुङ्कारस्य प्रयोगः। अनेन वाक्येन किंचित् अन्यदपि दर्श्यते भगवता भाष्यकारेण। किं दर्श्यते? यत् यथा वर्तमानकालस्य प्रयोगेण सामान्यतया वर्तमानकालस्य ज्ञानं भवति, तथैव सामान्य भविष्यत्कालस्य लृट् लकारेण प्रयोगः भवति, लृट् लकारेण ज्ञानं भवति, तथैव सामान्य भूतस्यापि ज्ञानं लुङ् लकार प्रयोगेणैव भवति। यद्यपि अत्र पपाच इत्यपि उक्तिः भवितुमर्हेत्, अपचति इत्युक्तिर्भवितुमर्हेत्, अपाक्षित् इत्युक्तिर्कथम् इत्यपि कश्चन विचारः कर्तुं शक्यते।
यतोहि भगवान पतंजलिः यत् शास्त्रस्य शुद्धं स्वरूपं तदेव प्रस्तौति सर्वत्र तथा स्थितिः वर्तते। तत्र प्रयोग विषये त्रिधा स्थितिः भगवतः भाष्यकारस्य वर्तते। प्रथमा पूर्णं शास्त्रानुकूलम्, अन्यत् तत्र लोकानुसारं लोक सहकृत शास्त्रानुसारम्। अतएव त्रिविधाः प्रयोगाः अपि एतैः दर्शिताः तत्र तत्र प्रकरणविशेषे। तदेव अत्र शास्त्रीयं पूर्णशास्त्रीयं स्वरूपं प्रस्तौति। अन्यथा केवलं भूतकालस्यैव चर्चायां परोक्षाद्यतन् भूतोऽपि भूतः कालः, अनद्यतन भूतोऽपि भूतः कालः, एवमेव अत्र सामान्य भूतः भूतः एव। त्रिष्वपि वर्तमानेषु अत्र सामान्य भूत परिज्ञानाय लुङ्लकारस्य प्रयोगस्य अत्र सत्त्वात् अत्र पूर्णशास्त्रीयं स्वरूपं सिद्ध्यति। एवं किम आकर्षित अपाक्षित एवं भूतः प्रयोगात्र इत्यर्थः। अत्र कैयटेनापि किञ्चित् विचारितं तथैव भट्टनागेशेनापि। अनयोरपि विचारः ज्ञातव्यः इति कृत्वा उच्यते किं करोति पचति इति। अत्र किं करोति पचति इति तत्र एतत् उदाहरणविशेषः कथं भाष्यकारेण प्रदत्तः। एतस्य सम्यक् आशयः प्रकट्यते प्रदीपकारेण। सामान्य विशेष भावेन सामानाधिकरण्यात् क्रिया विशेष वचनः पचादयः प्रतीयन्ते इत्यर्थः। सामान्य विशेष भावेन सामानाधिकरण्यं, सामानाधिकरण्यं कस्य भवति? सामान्य विशेषयोः, सामान्य विशेषयोः तत्र सामानाधिकरण्यं भवति। अत्र क्री धातुः क्रिया सामान्यस्य वाचकः, पचादयः क्रिया विशेष वचनः। क्रिया विशेषस्य क्रिया विशेषः उच्यते अनेन क्रिया विशेष वचनः। यही एक क्रिया विशेष वचनः पचादयः प्रतीयन्ते। यदा तु किं करोति इति पृष्टे न करोति आस्ते एव केवलम इति प्रतिवचनम तदा व्यापार मात्रस्य अवश्यं भावित्वात् व्यापार विशेष प्रश्नः प्रतिवचनं तु विशेष निराकरणेन इति बोध्यम्। अत्र पंक्तेः भाष्यपंक्तेः तात्पर्यं बोधयति। यदाति किं करोति इति पृष्टे न करोति आस्ते, न करोति आस्ते एव केवलम्। यद्यपि एतत् प्रतिवचनं भवति चेत् तदा किं स्यात्? व्यापारमात्रस्य अवश्यं भावित्वात्। व्यापारस्तु भवत्येव, न कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत्। अत्र कर्म शब्दः व्यापार सामान्यस्य बोधकः। न कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत्। व्यापार विधानं विना कस्यचिदपि जीवस्य स्थितिर्न भवति। सर्वे जीवाः यत्किञ्चित् व्यापारं कुर्वन्त्येव। अतः व्यापार मात्रस्य अवश्यं भावित्वात्। व्यापार मात्रस्य सामान्यस्य व्यापार कस्यचित् व्यापारस्य तत्र स्थितिर्भवत्येव।
अतः व्यापार विशेष विषय प्रश्न, सामान्य से प्रश्न न बहुत, व्यापार विशेष से विषय प्रश्न बहुत। प्रतिवचनम तो विशेष निराकरणेन, तो प्रतिवचनम किं भवेत्, यद् विशेषस्य निराकरणं भवेत्, विशेषस्य तत्र प्रतिवचनेन विशेषस्य कथनं भवेत् चेत् अत्र आस्ते इति कथनेन तत्र विशेषस्य ज्ञानं तथा न भवति। यद्यपि आस्ते इति क्रियाविशेषवचनः वर्तते, तथापि तस्य तादृशस्वरूपम् अत्र नोपलभ्यते इति कृत्वा न करोति इत्यादिना न करोति आस्ते एव केवलम् इति उत्तरस्य विषये विचारं स्वकीयं दत्तवान् प्रदीपकारः। नागेशभट्टात्र किञ्चित् विशिष्टं वक्ति। किं वक्ति नागेशात् उच्यते तावत्, ननु एकार्थबोधकत्वं सामानाधिकरण्यं न प्रकृते अतः, यथा समाभियुक्तम् एकाधिकरणो वृत्तित्वम्, एकस्मिन् एव अधिकरणे उभयोः वृत्तिः स्थितिर्भवति, तदा सामान्याधिकरणं भवति। तस्यैव सरलेन रूपेण अत्र प्रदर्शितं नागेशेन एकार्थबोधकत्वं सामान्याधिकरणम्। एकस्यैव यः शब्दः, यथा कमलशब्दः जलज शब्दः, उभयोः वाचकता, उभयोः तत्र उभयनिष्ठया वाचकता, तन्निरूपितवाच्यता तत्र पुष्पविशेषे एव वर्तते। अतः अनयोः सामानाधिकरण्यं भवति समानवाच्यत्वात्, समानार्थवाच्यत्वात्। अतः एकार्थबोधकत्वं भवति। तथा च धातुलक्षणे क्रिया तद्व्याप्यन्यतर वचनत्वं विवक्षितम्। सामान्य विशेषे किं भवति? सामान्य विशेषे धातुलक्षणे क्रिया तद्व्याप्यन्यतरत्ववचनम्। क्रियात्वव्याप्य धर्मः कः भवति? पचत्वादि धर्मः, पाकत्वादि धर्मः भवति। क्रियात्वधर्मः व्यापकधर्मः, पाकत्वादि धर्मः व्याप्यधर्मः, तो व्याप्य व्यापक भावः। तो यत्र व्याप्य व्यापक भावः भवति तत्रैव सामान्याधिकरणं भवति। अतएव उच्यते धातुलक्षणे क्रिया तद्व्याप्य अन्यतर वचनत्वं विवक्षितम् इति न दोषः। तत्र उच्यते क्री धातोः धातुना तत्र व्यापार सामान्य से विज्ञानं कथं भवति? यतोहि क्री धातुः गन्धनावक्षेपणादि बहुषु अर्थेषु वर्तते। तर्हि यदा बहुषु विशेषेषु अर्थेषु क्रिय धातोः विद्यमानत्वात् कथं व्यापार सामान्य से बोधकता तेन सिद्ध्यति? उच्यते यद्यपि करोतिर्गन्धनावक्षेपणादिषु वर्तते, तथापि कारक व्यापार एव तदर्थः प्रसिद्धः। क्रिया सामान्य अर्थः, व्यापार सामान्य अर्थः तस्य प्रसिद्धः वर्तते। प्रसिद्धार्थमादाय, प्रसिद्धार्थः सामान्य अर्थः, अप्रसिद्धार्थः यत् कदाचित् तस्य यस्य प्रयोगः भवति सः अप्रसिद्धार्थः, सः अर्थविशेषः। तत्र प्रकरण विशेषे एव तेऽर्थाः क्रिय इत्यनेन बोध्यन्ते इत्यर्थः। तथा विकारक व्यापार एव तदर्थः प्रसिद्धः इति भावः। तत्र यो व्यापार सामान्यवाची तस्य ज्ञानं कार्यते क्रिय धातुना, तद विशेषः व्यापार विशेषः पचादयः। अत्र व्यापार विशेषस्य ज्ञानं भवति पचादिना। तो पचादयः तो किं करोति इत्यस्य च यत् करोति तत् किम्, यद् व्यापारः भवति तत् सः व्यापारः कीदृशः
किं रूपः वर्तते इति व्यापार विशेष विषय प्रश्नोऽर्थः। व्यापार विशेष विषय प्रश्न भवति। सामान्य व्यापारः सु क्रियधातुना एव ज्ञातः भवति। करोति इत्यस्य यत् करोति तत् किम् इति व्यापार विशेष विषय प्रश्नोऽर्थः। एवं च यन्निष्ठतया प्रश्न विषय क्रियायाः करोति शब्दवाच्यायाः प्रतीतिः। यन्निष्ठतया यन्निष्ठतया यदर्थनिष्ठतया यदर्थ बोधकत्वेन अत्र व्यापार सामान्यस्य बोधकः क्रिया पचादयः व्यापार विशेषस्य बोधकः व्यापार वाचकत्वम् उभयत्र वर्तते। क्रिय धातावपि वर्तते पचादिष्वपि वर्तते। अतएव अत्र यदर्थ अत्र तत्र यत् यन्निष्ठतया प्रश्न विशेष क्रियायाः करोति शब्दवाच्यायाः प्रतीतिः। यन्निष्ठता यदर्थनिष्ठतया प्रश्न विषय क्रियायाः करोति शब्दवाच्यायाः क्रियायाः प्रतीति भवति तन्निष्ठयत एव तदर्थनिष्ठत एव उत्तरभूत पचति शब्दवाच्य क्रियायाः प्रतीतिरपि तेनैव भवति। अत्र व्यापारः सामान्यस्य बोधकः भवति तथा पचादीनां बोधकः भवति। तेन पचादयः इति पचति इत्यादीनि उत्तराणि तस्य भवन्ति। किं करोति यत् करोति तत् किमिति व्यापार विषयः प्रश्नः। एवं च यन्निष्ठतया प्रश्न विषय क्रियायाः करोति शब्दवाच्यायाः प्रतीतिः तन्निष्ठत एव उत्तरभूत पचति शब्दवाच्य क्रियायाः प्रतीतिः इति तयोः सामानाधिकरणम्। अत्र सामान्य विशेषयोः सामानाधिकरणं भवति। क्रियधातुः व्यापार सामान्यस्य बोधकत्वेन अत्र तिष्ठति। एवं व्यापार विशेषस्य बोधनाय अत्र पचादयः तिष्ठन्ति कृत्वा उभयोः सामानाधिकरणत्र वर्तते। तत्र क्रियाप्रश्नजनक जिज्ञासायाः तद्विषयोत्तरेणैव निरासात् क्रिया प्रश्नजनकाया जनिकाया जिज्ञासा तस्याः समाधानं तत्र पचति इत्यादि उत्तरेणैव तस्य समाधानं भवति निरासात्। अत्र येषां करोत्यादीनां पचति इत्यादीनां समेषां क्रियावाचकत्वं तिष्ठति एतत्स्वरूपः। तदा उच्यते चेत् सामानाधिकरणेनैव तत्र क्रियावाचकत्वं सिद्ध्यति तर्हि पनसः वृक्षः इतिवत् पचति करोति। एवं तत्र यथा पनसः वृक्षः एवं प्रयोगः न भवति। पनसः वृक्षः इति प्रयोगः न भवति। वृक्ष पनसः इत्युक्ते सति अत्र पनसनामधेयः कश्चन वृक्षविशेषः इति तस्य ज्ञानं भवति। तथैव अत्र यदा क्री धातुः व्यापारस्य वाचकः पच धातुः व्यापारस्य वाचकः तर्हि किं करोति पचति या पचति करोति एवं रूपेण तत्र सहैव प्रयोगस्य स्थितिरेव भवितुमर्हति। कथं भवता इत्थम् उच्यते किं करोति पचति तदा उच्यते केवलस्य धातोः प्रयोगाभावेन तिङ् प्रयोगे तदर्थ पौनरुक्त्य भीत्या तथा प्रयोगाभावात्। केवलस्य धातोः केवलस्य धातु यथा अत्र पनसः इति प्रयोगः भवति। पनसनामधेयः कश्चन वृक्षः इत्यस्य प्रतीतिः भवति। तथैव अत्र पच इति कथनेन पाकक्रियाः प्रतीतिरेण भवति। कथम् अपदं न प्रयुञ्जीत इति नियमस्य जागरूकत्वं तर्हि किं स्यात् तिङन्तस्य प्रयोगः भवति पचति। केवलस्य धातोः प्रयोगः तिङ् प्रयोगे तदर्थ पौनरुक्त्य भीत्या तिङन्तस्य प्रयोगः भवति। तदर्थ पौनरुक्त्य भीत्या तस्य प्रयोगः सम्भवात् चेत् इत्थम् उच्यते तर्हि अत्र पुनः पुनरुक्ति स्यात्। पुनरुक्ति भीत्या अत्र तथा प्रयोगः न भवितुमर्हेत्।
अतः यत्र तु नेदृशं बाधकं तात्पर्यं किं यत्र एकेनैव धातुना तस्य अर्थविशेषस्य प्रतिर्भवति तत्र सहैव धातुद्वयस्य प्रयोगः न भवति किंच तिङन्तस्य प्रयोगः भवति किन्तु यत्र अविरोधित्वेन तिष्ठति यदा एधामास एधांचका एधांचक्रे एधां बभूव इत्यादिषु तत्र तथा प्रयुज्यते एवं अत्र उच्यते असधातुः अपि यथा कैयटेन कथितं यदा तु किं करोति इति प्रश्ने पृष्टे न करोति आस्ते एव केवलम् इति उच्यते तत्र वस्तुतः उच्यते आसेरपि क्रिया विशेषत्वम् आस तत्र अस धातु आस्ते आस धातु आस उपवेशने आसेरपि क्रिया विशेषत्वम् आस धातु अपि क्रिया विशेषस्य वाचकम् आस्ते तिष्ठति अर्थात किमपि न करोति इत्यर्थः तत्र अमत एव गमनासन अमत एव गमनाशनाशयन संशयात् प्रश्ने आस्ते इति प्रतिवचनं भवति तत्र गमनाशन शयन संशयात् प्रश्ने यदा तत्र का कः क्रिया विशेषात्र वर्तते इति विषये किंचित् ज्ञानं नास्ति चेत् तर्हि संशयः भवति गच्छति आस्ते शेते वा इति संशये आस्ते इति प्रतिवचनं भवति क्रिया विशेष विषयस्य प्रश्नस्य सत्त्वात् तत्र आस्ते इति प्रयोगः तेन ज्ञायते आस्ते इत्यपि क्रिया विशेषस्य वाचकः अतएव गच्छति आस्ते शेते वा इति प्रश्ने आस्ते इति प्रतिवचनं भवति इत्थम् एतादृशः विचारः अत्र सञ्जातः अधुना प्रश्नः भवति केवलं धातुः प्रयोगः न भवति अपि तु प्रकृति प्रत्यय विशिष्टस्य समुदायस्य भवति पचति गच्छति इत्यादीनां प्रयोगः तदैव व्यापारादि अर्थः तत्र प्रतीयते व्यापार विशेषो व्यापार सामान्यो करोति इत्यादि व्यापार सामान्यस्य पचति गच्छति खादति इत्यादिषु व्यापार विशेषस्य प्रतीतिर्भवति अनेन ज्ञायते केवलः धातुः अर्थवान् नास्ति तत्र प्रत्ययस्यापि तत्र अर्थः वर्तते कदाचित् उपसर्गस्य प्रयोगः भवति तस्यापि अर्थः तथा भवति यथा भवति अनुभवति भवति इति न केवलं सत्ता मात्रम् उच्यते अनुभवति इत्यर्थः ज्ञान विशेषस्य वाच्यता तिष्ठति फलतः अत्र क्रियावचनो धातुः यद् भवान् प्रतिपादयति तत्र उपसर्गस्य धातुत्वं न भवति प्रत्ययस्य धातुत्वं न भवति इत्यस्यापि कथनं करणीयम् क्रियावचने उपसर्ग प्रत्यय प्रतिषेधः क्रियावचनो धातुः यदा इत्थमुच्यते तदा उपसर्ग विशिष्टेन कश्चन तत्र भिन्नः व्यापारः आयाति केवलं पचति इत्युक्त्या भिन्नः व्यापारः आयाति प्रपचति इत्युक्त्या कश्चन भिन्नः व्यापारः आगच्छति तेन अत्र प्रकृष्टत्व व्यापारः या विकृत्यनुकूल व्यापारः या वर्तते तस्य सः तत्र उपसर्गस्यार्थः
एवं प्रत्यस्यापि अर्थः। तो प्रकृति प्रत्यय विशिष्टस्य प्रकृति प्रत्यय उपसर्ग विशिष्टस्य च अर्थः सः तत्र व्यापार रूपः अर्थः अत्र ज्ञायते। फलतः तत्र संपूर्णस्य संघातस्य अर्थवत्ता स्वीकरणीया। पृथक्तया धातोः तत्र व्यापार सामान्य व्यापार विशेषे वा तत्र न स्वीकरणीयः इति कस्यचित् उक्तिः। अत्र प्रश्नः भवति केवलं धातु मात्रा तादृशः अर्थः कथं न सिद्ध्यति। कथं भवान् उत्सर्गस्य प्रत्ययस्य च व्यापार विशेष बोधक विषये तस्य निषेधं कर्तुं वाञ्छति। उच्यते किं पुनः कारणं न प्राप्नोति संघातेन अर्थगते। समुदाय अर्थवान् तत्र दृश्यते। पचति इति कथनेन भिन्नार्थः प्रतीयते, प्रपचति इति कथनेन भिन्नार्थः प्रतीयते। प्रपचति इति समुदायेन तत्र कस्यचित् भिन्नस्य अर्थस्य प्राप्तिर्भवति, अतः समुदायः अर्थवान् अत्र वर्तते। फलतः तत्र व्यापारस्य या क्रिया विशेषस्य प्रतीतिर्या भवति, क्रिया सामान्यस्य वा प्रतीतिर्भवति, तेन सप्रत्ययस्य सोपसर्गस्य भवति, केवलं धातोर्न भवति। अतः संघातेन अर्थो गम्यते सप्रकृतिकेन सप्रत्ययकेन सोपसर्गेण। अतः अत्र प्रत्ययस्य तत्र व्यापारवाच्यता न भवेत्, उपसर्गस्य व्यापारवाच्यता न भवेत्, केवलं धातुमात्रस्य व्यापारवाच्यता भवेत्। एतदर्थम् अत्र किञ्चित् करणीयम्। एकः आक्षेपः, अपरोऽपि आक्षेपः अस्ति भवति विद्यतीनां च धातुत्वम्। अस्ति भवति विद्यते, अत्र विद्यति नाम इति। अत्र अस्ति इति भवति इति विद्यति इत्यत्र इकस्तिपो धातु निर्देशे इति सूत्रेण तिप् प्रत्ययः। न तु तत्र तत्र तिप्तझि इति सूत्रेण अत्र तिप् प्रत्ययः इति भवति। अतएव तत्र विद्यति, विद्यति नाम विदधातु, अत्र तिप् धातु निर्देश है। तथा भवति इत्यस्य भू धातु, अस्ति इत्यस्य अस धातु, विद्यत्यत्र विदधातु। धातु तत्र मात्रस्य बोधनाय अत्र एकस्तिपो धातु निर्देश सूत्रेण अत्र तिप् प्रत्ययः भवति। अतएव अस्ति भवति विद्यतीनां च धातु संज्ञा वक्तव्या। यथा हि भवता करोति न पचादीनां सामानाधिकरणं दर्शितं न तथा अस्त्यादीनां निदर्श्यते। नहीं भवति किं करोति अस्ति। अत्र करोति न सामान्य यथा पचादीनां दर्शितं तथा भवति इत्यादीनां न दर्शितं वर्तते। सामानाधिकरणे अभावात् अत्र क्रियावाचित्वं न सिद्ध्यति, क्रियावाचित्वाभावात् एतेषां धातु संज्ञैव न स्यात्। अतः अस्ति भवति विदित्यानां धातु संज्ञा वक्तव्या, धातु संज्ञा एतेषां स्यात्, धातुत्वं स्यात्। यथा हि भवता करोति न पचादीनां सामानाधिकरणं दर्शितं न तथा अस्त्यादीनां, तथा न दर्शितम्। एवं नास्ति भवति किं करोति अस्ति, किं करोति भवति, किं करोति अस्ति, एवं रूपेण सामानाधिकरणं कुत्रापि न दृश्यते इत्ययं दोषः। फलतः एतेषां धातुत्वं पृथक्तया कथनीयं क्रियावाचित्वाभावात् इति प्रश्नः। अपरोऽपि तत्र एतस्य समाधानं पूर्वं प्रस्तौति भाष्यकारः वार्तिकग्रन्थेन सहैव। प्रत्ययार्थस्य अव्यतिरेकात् प्रकृत्यन्तरेषु। किं तात्पर्यम्?
प्रत्ययार्थस्य अव्यतिरेकात्, अव्यतिरेकात् नाम अभेदात्, प्रकृत्यंतरेषु तत्र प्राप्यते, प्रकृत्यंतरेषु और भिन्नार्थकेषु प्राप्यते, भिन्नार्थकेषु प्रकृत्यंतरेषु, भिन्नार्थक प्रकृत्यंतरेषु, तेन मन्यामहे धातुरेव क्रियाम् आ, यथा पचति इति भवति, पठति इति भवति। तो ति इति पच धातु, पच शब्दादपि दृश्यते, पठ शब्दादपि दृश्यते। अत्र ति इत्यस्य कश्चन भिन्नः अर्थः न प्रतीयते, पचति पठति इत्यत्र कस्यचित् भिन्नार्थस्य प्रतीतिर्न भवति, किन्तु पच इति सम्बन्धात् तस्य पाकः अर्थः भवति, पचति इत्यत्र पाकानुकूलव्यापारः। तथैव अत्र पठति इत्यस्य अधिगमानुकूलव्यापारः, व्यक्तोच्चारणानुकूलव्यापारो वा। अत्र प्रकृत्यर्थः अन्यश्च अन्यश्च, अत्र प्रकृत्यर्थः भिन्न भिन्न, एकत्र पच रूपा प्रकृति, एकत्र पठ रूपा प्रकृति। प्रत्ययार्थः सैव, सैव प्रत्ययार्थः पचति इत्यत्र वर्तते, पठति इत्यत्र वर्तते, किन्तु भिन्नस्य व्यापारस्तत्र प्रतीतिः वर्तते। अतः अनेन ज्ञायते यत् पच धातुः पठ धातुः एतस्य अर्थविशेषः अत्र दत्तः वर्तते। एवं अग्रे उच्यते धातोश्चेर्थाभेदात् प्रत्ययान्तरेषु, धातोः अर्थाभेदात् प्रत्ययान्तरेषु मन्यामहे धातुरेव क्रियाम् आह। तो धातोः अर्थाभेदात्, धातोश्च अर्थाभेदात् प्रत्ययान्तरेषु, तो अर्थाभेदात् प्रत्ययान्तरेषु मन्यामहे। अत्र ति इत्यत्र पचति इत्यत्र या ति वर्तते, पठति इत्यत्र या ति वर्तते, तत्र अर्थस्य अभेदः भवति। एकत्व विशिष्ट कर्तृत्वार्थः कर्तृत्वार्थः एव अत्र प्रत्ययस्य वर्तमान काल। अतएव अत्र धातुरेव क्रियामा, धातु तत्र धात्वर्थः तत्र भिन्न भिन्न प्रतीयते, पचति इत्यत्र भिन्नार्थः, पठति इत्यत्र भिन्नार्थः। अनेन ज्ञानं भवति धातुरेव क्रियां कथयति, अनेन कथयति। इत्थमपि दृश्यते पक्तिः पचनं पाकः, पक्ति इत्यत्र तिन् प्रत्ययः, पचनम् इत्यत्र ल्युट् प्रत्ययः, पाक इत्यत्र घय प्रत्ययः। पक्ति इति स्त्रीलिङ्गः, वचनं पचनम् इति नपुंसकलिङ्गः, पाक इति पुल्लिङ्गः। अत्र प्रकृतिः एकैव पच इति, प्रत्ययार्थः भिन्न भिन्नः भिन्नः। एकत्र तिर् इति वर्तते, एकत्र ल्युट् इति वर्तते, एकत्र घञ् इति वर्तते। तो प्रत्ययार्थः अन्यान्यश्च भवति, किन्तु प्रकृत्यर्थः स एव, प्रकृत्यर्थः स एव विद्यते, भिन्नः अर्थः तस्य नास्ति इत्यर्थः। अग्रे च एतस्य समाधानं वक्ति। तत्र एतस्य शब्दस्य अयम् अर्थः अस्ति, एतस्य शब्दस्य अयम् अर्थः नास्ति। एतस्य ज्ञानं कथं क्रियते? प्रश्नः भवति। भाष्यकारः कथयति अन्वयाच्च व्यतिरेकाच्च, अन्वय व्यतिरेकाभ्यां प्रश्नः भवति कः असौ अन्वयः, कः असौ व्यतिरेको वा। सामान्य रूपेण तत्र कारणसत्त्वे कार्यसत्ता अन्वयः, कारणाभावे कार्याभावः व्यतिरेकः।
अन्वय व्यतिरेकाभ्यां कार्यकारणाभ्याम इति तत्र विचारः भवति। अत्रापि अन्वयाच्च व्यतिरेकाच्च, तो अन्वयस्यापि दृष्टिः कर्तुं शक्यते, व्यतिरेकस्यापि दृष्टिः कर्तुं शक्यते। प्रश्नः भवति को असौ अन्वयः व्यतिरेको वा, अर्थात् तत्र अन्वयस्य व्यापारस्य च प्रतीति कथं भवति, कथं ज्ञायते अत्र एतादृश अन्वय एतादृश व्यतिरेक। उच्यते इह पचत्युक्ते कश्चित् शब्दः श्रूयते, पच शब्दः चकारान्तः, अति शब्दस्य प्रत्ययः। पचति उच्यते तर्हि पच अति आहत्य पचति। पच इति भिन्नः शब्दः, अति इति भिन्नः शब्दः। तो अत्र पचति इत्युक्ते कश्चित् शब्दः श्रूयते पच, कश्चित् शब्दः पच शब्दः चकारान्तः श्रूयते, एवं अति शब्दश्च सः प्रत्ययः भवति। अर्थोऽपि तादृशः कश्चन भिन्नः भिन्नः उभयोः प्राप्यते। अर्थोऽपि कश्चित् गम्यते विक्लितिः कर्तृत्वमेकत्वञ्च। तो विक्लिति इत्यर्थः विक्लितिर्नाम विक्लित्यनुकूलव्यापारः। अत्र विक्लिति शब्दः व्यापारस्यापि उपलक्षकः। अतएव इमं भाष्यग्रन्थमादाय प्रतिपक्षिणः विक्लितिरेव तत्र धात्वर्थः फलमात्रं धात्वर्थः इति साधयन्ति, किन्तु एवं नास्ति। अत्र विक्लितिः विक्लित्यनुकूल व्यापार इत्यस्य बोधकः वर्तते। उपलक्षणतया अत्र भाष्यकारेण अत्र प्रयुक्तः अयं शब्दः। अर्थोऽपि कश्चित् गम्यते विक्लितिः कर्तृत्वम् एकत्वञ्च, कर्तृत्वम् एकत्वञ्च इत्यर्थः कस्य अति इत्यस्य। अत्र तिप् प्रत्ययः लकारस्य स्थाने तिप्तजि इत्यादि सूत्रेण अत्र वर्तमाने लट् इतने लट् लकारस्य वर्तमान काले सत्वात्, अथ च कर्तरि तथा लकारस्य सत्वात्, एकवचने ति इत्यस्य प्रयोगात् अथ वर्तमान कालः कर्तृत्वम् एकत्वञ्च उपलक्षितं भवति। अतएव अत्र अर्थोऽपि कश्चित् गम्यते विक्लितिः कर्तृत्वम् एकत्वञ्च, कर्तृत्वमपि गम्यते विक्लितित्वमपि गम्यते। अग्रे तत्र विचारः भवति पठति इत्युक्ते कश्चित् शब्दः हीयते, कश्चित् उपजायते, कश्चित् अन्वयते। अत्र यथा पचति तथैव पठति, किन्तु अत्र किं भवति आवोद्वाप भवति। पठति इत्युक्ते कश्चित् शब्दः हीयते, कः शब्दः हीयते पच इति शब्दः हीयते, पठति शब्दः उपजायते। पठति इत्युक्ते कश्चित् शब्दः हीयते, कश्चित् जायते, कश्चित् अन्वयते। तथैव पठ इत्युक्तेपि अत्र पच शब्दो हीयते, पठ शब्दः उपजायते, अति इत्यस्य शब्दस्य तत्र अन्वयः भवति। अति शब्दो अन्वयः। अर्थोऽपि कश्चित् गम्यते, कश्चित् उपजायते, कश्चित् अन्वयः। तो कः अर्थः अत्र गम्यते, कः अर्थः उपजायते, कः अर्थः हीयते, एवं रूपेण तत्र प्रश्नः भवति। विक्लितिर्हीयते, अत्र विक्लिते तत्र हीयते भवति। अग्रे पठिक्रियोपजायते, पठिक्रियायाः उपजनं तत्र उपजननं भवति। अर्थोऽपि कश्चित् गम्यते
कश्चित् कर्थोपीयते कश्चित् उपजायते कश्चित् तन्वदि विक्लति हीयते पठिक्रियो उपजायते कर्तृत्वं कित्वं चान्वये। एवं अत्र धातुद्वये एतादृशी स्थितिर्भवति। तत्र ज्ञायते ते मन्यामहे यः शब्दः हीयते तस्य असौ अर्थः यो अर्थः हीयते यह शब्द उपजाये तस्य असौ अर्थः उपजायते यह शब्दः अन्वयी तस्यासौ अर्थः योऽर्थोऽन्वयी। अत्रोच्यते यथा एतादृशं भवति। पचति इत्युक्ते पठति इत्युक्ते पचति इत्युक्ते विक्लते विक्लितनुकूल व्यापारस्य प्रति विशेष रूपेण भवति। शावाण्या प्रतीतिर्भवत्येव सर्वत्र। एवं पठति इत्युच्यते चेत् तदा अत्र व्यक्तोच्चारणानुकूल व्यापार रूपः व्यापारस्य यथा प्राप्तिर्भवति अत्र प्रत्यार्थः स एव या पचति इत्यत्र उक्तः आसीत्। अतएव अत्र उच्यते यो शब्दः हीयते तस्य असौ अर्थः यः हीयते यः शब्दः उपजायते तस्य असौ अर्थः यः उपजायते। अर्थात अत्र उच्यते यह शब्द हीयते तस्य असौ अर्थः यह हीयते यह शब्द उपजायते तस्य असौ अर्थः यह अर्थः उपजायते। एवं रूपेण यह शब्दः शब्दोन्वयी तस्य असौ अर्थः यो अर्थोन्वयी। तात्पर्यं किम् एतस्य आगतम्। यह शब्दः हीयते तस्य असौ अर्थः यह शब्दः तत्र हीयते हीयते नाम तस्य त्यागः भवति। ओहा त्यागे यह शब्दः हीयते अर्थात् यह शब्दस्य तत्र त्यागः भवति तस्य असौ अर्थः यः। तो तत्र यथा शब्दः हीयते शब्दात् प्राक् तस्य यह अर्थः निर्धारितः आसीत् तस्यापि हानिर्भवति। एवं रूपेण अयं विचारः समायाति। तत्र उच्यते अनेन यद्य एतस्य व्याख्यानं कयिटः अतिशब्द विषये कथयति। यद्यपि अयं प्रत्यय समुदायः तथापि प्रकृति भागावबोधपरत्वात् प्रत्यय भाग पर्यालोचने अनादरादि। अत्र अति इति कथम् उक्तम्। तीति प्रत्यय अति इत्यत्र अशब्द प्रत्ययस्य अंशः ति इति प्रत्ययस्य अंशः। तर्हि अति इति प्रत्यय समुदायः न च केवलः प्रत्ययः। तर्हि अति इति प्रत्यय इति कथनस्य का आवश्यकता कथं सञ्जाता इत्यपि प्रश्नः अत्र भवति। कैयटः एतस्य समाधानं विददाति। यद्यपि अयं प्रत्यय समुदायः तथापि प्रकृति भागावबोधपरत्वात् प्रकृति भागावबोधकत्वम् उभयत्र वर्तते। तो तेन धर्मेण प्रत्यय भागे पर्यालोचने अत्र प्रकृति भाव बोधक परता तत्र अन्वयी नास्ति इत्यादि रूपेण किमपि समाधानं तत्र नास्ति। अत्र तु यद्यपि अयं प्रत्यय समुदाय तथा प्रकृति भागबोध परत्व रूप धर्मः तत्र अति इत्यत्र वर्तते। अतः प्रत्याभाग पर्यालोचने प्रकृति प्रत्यय भागावबोध पर बोधकम् एतद्वाक्यम् एव रूपेण तत्र कथञ्चित् स्वीकरणीयं भवति। अग्रे तत्र एतस्य विषये विचारः प्रवर्तते। विषमः उपन्यासः भवतः यत् कथनं वर्तते तत् शोभनं न प्रतीयते। कथं न प्रतीयते शोभनं। यतो हि
बहवः हि शब्दाः एकार्थाः भवन्ति। एकार्थः पर्यायरूपाः, बहवः शब्दाः एवं भूताः सन्ति। यथा इन्द्रः, शक्रः, पुरुहूतः, पुरन्दरः, एते समानार्थकाः शब्दाः सन्ति। एवं कन्दुः, कोष्ठः, कुसूलः, एते भी समानार्थकाः शब्दाः सन्ति। यदा एकश्च शब्दो बहुवर्थः इत्येव वर्तते, यत्र अक्षाः, पादाः, माषाः इति एतेषां तद्दलशं स्वरूपं वर्तते। फलतः अत्र अति इत्यत्र प्रत्यत्वधर्मस्य उभयत्र सत्त्वात् अत्र प्रत्ययपदेन तादृशम् उच्चारणं तस्य शब्दस्य कृतं वर्तते। अतः किम् अनेन किम् आयातम्? साधीया अर्थवत्ता न साधीया अर्थवत्ता सिद्धे। इत्थं तत्र व्याख्यानेन या अर्थवत्ता आवश्यकी वर्तते सा सिद्धा न भविष्यति। उच्यते नापि ब्रूमः अर्थवत्ता न सिद्धे। अर्थात इत्थं वयं न ब्रूमः यत् अर्थवत्ता न सिद्ध्यति। तर्हि किं कथ्यते? वर्णिता ही अर्थवत्ता अन्वय व्यतिरेकाभ्यामेव, अर्थात अन्वय व्यतिरेकाभ्यामेव अर्थवत्ता वर्णिता भवति। तत्र कुत एतद् अयं प्रकृत्यर्थः अयं प्रत्यार्थः इत्यस्य ज्ञानं कथं क्रियते? वचत् इत्युक्ते अत्र अयम् अर्थः प्रकृत्यर्थः, प्रकृतेः, अयम् अर्थः प्रत्ययस्य, एतस्य ज्ञानं कथं भवितुमर्हति? सा अर्थवत्ता प्रकृति प्रत्यय समुदाय मादैव तत्र निर्धार्यते। वर्णिता ही अर्थवत्ता अन्य व्यतिरेकाभ्यां तत्र कुत एतद् अयं प्रकृत्यर्थः, एतस्मिन् अर्थे एव एतावान् अंशः प्रकृत्यर्थः, एतावान् अंशः प्रत्ययार्थः इत्यस्य ज्ञानं कथं स्यात्? न पुनः प्रकृतिरेव तत्र उभावर्थौ ब्रूयात् प्रत्ययो। प्रकृत्यैव उभयोः अर्थयोः बोधकता स्वीकरणीय अथवा प्रत्ययस्य उभय अर्थ बोधकता स्वीकरणीय। किमायातम् अनेन इति कश्चन प्रश्नः भवति। अत्रोच्यते समान शब्दा एते एवं स्युः। एते शब्दाः समान शब्दाः, सामान्य शब्दाश्च नान्तरेण प्रकरणं विशेषण विशेषो अवतिष्ठन्ते। यदा कश्चन प्रकरण विशेषः नास्ति, किंचित् विशेषणं नास्ति, तर्हि सामान्यार्थकाः ये शब्दाः ते विशिष्टम् अर्थं नैव बोधयन्ति, सामान्य अर्थमेव बोधयन्ति। यतस्तु खलु नियोगतः पचति इत्युक्ते स्वभावतः कस्मिंश्चित् विशेषे पच शब्दो वर्तते, अतो मन्यामहे नेमे सामान्य शब्दाः। यदा करोति इत्यादिना सामान्यस्य व्यापारस्य प्रतीतिर्भवति, तदर्थ विषये पचति चेत् इति प्रयोगः क्रियते, तदा किं भवति? स्वभावतः कश्चित् विशेषे अर्थे पच शब्दस्य शक्तिर्वर्तते, पच शब्दो वर्तते। अतः अनेन ज्ञायते पचादयः एते सामान्य शब्दार्थ सामान्य अर्थस्य बोधकाः न सन्ति, सामान्य व्यापारस्य बोधकाः न सन्ति, व्यापार विशेषस्य बोधकाः एते वर्तन्ते। न चेत् सामान्य शब्दाः प्रकृति प्रकृत्यर्थे वर्तते, प्रत्ययः प्रत्ययार्थे। यतो हि न चेत् अत्र सामान्य शब्दाः न भवन्ति तर्हि प्रकृति प्रकृत्यर्थे वर्तते, प्रत्ययः प्रत्यार्थे वर्तते। प्रकृत्या तत्र प्रकृत्यर्थस्य बोधः, प्रत्ययेन प्रत्यार्थस्य बोधः, एवं रूपेण भिन्नार्थकत्वात् तत्र विशिष्ट प्रतीतिः या भवति तत् उभयोः आदौ वर्तते, किन्तु भिन्ने भिन्ने अर्थे तस्य सत्ता वर्तते। एवमेव क्रिया तत्र उपसर्ग विषये भवतः प्रश्नः आसीत्। यत् क्रियावचने उपसर्ग प्रत्यय प्रतिषेधः,
तर्हि उपसर्गस्य निराकरणम् अवशिष्टं वर्तते। अत्रोच्यते क्रियाविशेषकः उपसर्गः पचतीति क्रिया गम्यते तां प्रो विशिनष्टि। अत्र प्रो इति प्रयोगः कथं वर्तते? प्रपरा अपसम् इत्यत्र प्रभृतयः ये शब्दाः सन्ति ते उपसर्गाः निपाताः धातुयोगे उपसर्गसंज्ञकाः गतिसंज्ञकाः सामान्यतया निपाताः। स्वरादिनिपातमव्ययमिति सूत्रेण तत्र अव्ययसंज्ञा भवति, तेन प्र इत्येव स्यात्। तर्हि प्रह विशिनष्टि इति प्रयोगः करणीयः। प्र विशिनष्टि तत्र प्रह विशिनष्टि इति उच्यमाने अत्र सन्धौ प्रो विशिनष्टि इति प्रयोगः कथं संजातः? अत्रोच्यते अत्र प्रो शब्दः तस्य प्रपरा अपसम् इति घटकस्य प्र इत्यस्य बोधकत्वेन प्रशब्दत्वेन प्रशब्दस्य प्रयोगः, न तु निपातत्वेन प्रयोगः। तस्य निपातसंज्ञकस्य प्रशब्दस्य बोधकत्वेन प्र इति शब्दस्य प्रयोगात् तदर्थमादाय तस् प्रातिपदिकसंज्ञायां जातायां नैव सुबुत्पत्ति। यतो हि अयं प्रः शब्दः प्रशब्दस्य बोधकत्वेन प्रयुक्तः निपातसंज्ञकः नास्ति। फलतः एतस्य प्रातिपदिकसंज्ञायां जातायां सुबुत्पत्तौ सत्यां प्रः इति रूपं भवति। सन्धौ सत्यां सन्धौ सति तत्र प्रो विशिनष्टि इति भवति। तो पचत् इत्यादिना तत्र या क्रिया गम्यते तां क्रियां क्रियाजन्य अर्थम प्रो विशिनष्टि अर्थात विशेषम अर्थम तत्र द्योतयति इत्यर्थः। तेन पचति सुपचति प्रपचति दुःपचति इत्यादौ अर्थ तत्तदर्थ विशेषस्य ज्ञानं क्रियते। अनेन ज्ञायते यत् प्र इत्यस्य भिन्नः अर्थः तत्र व्यापारार्थः तस्य नास्ति। क्रियावाचकत्वं प्रादिषु नास्ति इत्यर्थः। भिन्नार्थः पस्वोपकत्वात् अतएव द्योत्यार्थः एव तस्य प्रसिद्धः भवति, वाच्यार्थः तस्य नास्ति। अत्र नागेशभट्टः तत्र न एवं तत्र तु अन्यद् वर्तते। नागेशभट्टः अन्यत्र प्रत्याह प्रत्यार्थे इत्येव। तो क्रियाविशेषकः उपसर्गः इत्यत्र प्रो इति पचेः उत्कृष्ट क्रियापरत्वं द्योति इत्यर्थः। प्रो विशिनष्टि अर्थात पच धातो उत्कृष्ट क्रियापरत्वं तत्र प्रो इति तत्र द्योतयति इत्यर्थः। अर्थात द्योत्यार्थः तस्य प्रसिद्धः वर्तते। स च द्योत्यार्थः तस्य क्रियायाः विशेषकः वर्तते, क्रियाबोधकः नास्ति इति वक्तुं शक्यते। अत्र एका शंका अपरापि भवति चेत् क्रियाविशेषकाः एते उपसर्गाः भवन्ति तर्हि सर्वत्रैव तादृशी स्थितिः स्यात्। किन्तु अधीते अध्येति इत्यादौ तु यः धात्वर्थः तस्यैव प्रतीतिर्भवति। विशिष्टस्य कस्यचित् अभिन्नस्य अर्थस्य प्रतीतिः अधीते इति कथनेन एव अध्येति इति कथनेन न भवति। यतो हि अयं नियमः वर्तते इङ्गध्ययने धातुः नित्यम् अधिपूर्वः प्रयुज्यते। एवम् इक् स्मरणे इति धातुः अयमपि धातुः सर्वदैव अधिपूर्वः एव प्रयुज्यते। अत्र एतेषां भिन्नार्थः कश्चन अप्रसिद्धः वर्तते। अतः अत्र तु क्रियावाचकत्वम् अनयोः भवितुम् अर्हति इति मत्वा प्रश्नः। यद्यपि अत्र धातुः उपसर्गं
न व्यभिचरति उपसर्गस्तु धातुं व्यभिचरति अर्थात धातु उपसर्गम न व्यभिचरति अर्थात धातु उपसर्गस्य उपस्थापकं न भवति स्वकीयस्य अर्थस्य उपस्थापकं भवति किंतु उपसर्गः धातुं व्यभिचरति उपसर्गः धातोः यः मुख्यार्थः प्रसिद्धः तस्य अन्यम अर्थम उपस्थापयति अतएव व्यभिचरति यह अर्थः धातुना सर्वत्र प्रसिद्धः वर्तते तस्मात् भिन्नार्थस्य उपस्थापकता भवति उपसर्गस्य तदा इत्थं वक्तुं शक्यते उपसर्गः क्रिया विशेषकः भवति किंतु यत्र तथा नास्ति तत्र किं करणीयम् यत्र धातु उपसर्गं न व्यभिचरति उपसर्गस्तु धातुं व्यभिचरति तत्र किं करणीयम् ते मन्यामहे य एवं अस्य अधेः अन्यत्रार्थः स इहापि तत्र किं करणीयम् उच्यते न एवं तत्र किञ्चित् तत्र अवशिष्टं वर्तते क्षम्यतां यद्यपि तावत् शक्यते वक्तुं यत्र धातु सर्गं व्यभिचरति यत्र न खलु तं व्यभिचरति तत्र कथम अध्येति अधीते इति ग्रन्थः अवशिष्टः आसीत् अर्थात यत्र धातुः उपसर्गं व्यभिचरति उपसर्गात् भिन्नम् अर्थम् उपसर्गेण तत्र धातोः भिन्नम् अर्थम् उपस्थापयति तत्र शोभनम् किन्तु यत्र खलु तं न व्यभिचरति यत्र उपसर्गः धातोः भिन्नार्थं नोपस्थापयति तत्र एतस्य तात्पर्यं यत्र न खलु तं व्यभितं धातोर्धात्वर्थं न व्यभिचरति तस्मात् भिन्नार्थं नोपस्थापयति यथा अध्येति यत्र अध्ययने धातु अधीते इत्यत्र तो अध्येति इत्यत्र इक स्मरणे धातु अधीते इत्यत्र इंगध्ययने इति धातु उपसर्ग व्यभिचारी धातु स्थले अत्र कथं स्यात् एतत् समाधानं वदति यद्यपि अत्र धातु उपसर्गं न व्यभिचरति उपसर्गस्तु धातुं व्यभिचरति उपसर्गस्तु धातुं व्यभिचरति उपसर्गस्तु धातुं व्यभिचरति इत्यस्य किं तात्पर्यम् उपसर्गः धातोः अर्थमेव उपस्थापयति इत्यर्थः अर्थात् स्वकीयं भिन्नम् अर्थं न द्योतयति ते मन्यामहे य एव अस्य अधेः अन्यत्रथा स इह अधि इत्यस्य यः अन्यत्र अर्थः कश्चन प्रसिद्धः वर्तते स एव अर्थः अत्रापि स्वीकरणीयः प्रश्नः भवति कः पुनः अन्यत्र अधेः अर्थः उच्यते अधि उपरि भावे यथा अधिगच्छति प्राप्नोति या उपरि गच्छति अध्यधि लोकम हरि तो लोकात् उपरि वर्तते हरि तो अधीत्यस्य उपरि भावे अर्थः वर्तते तो अधीतेत्यत्र उपरि भावः अर्थः अत्रापि तत्र स्वीकरणीयः तेन एतस्य तत्र ज्ञानं भवति किं ज्ञानं भवति अत्र विशिष्टार्थः कश्चन गम्यते अधीते इत्यस्य केवलं सामान्यार्थः न भवति अपितु विशिष्टार्थयुक्तानां शब्दानां पठनं विधिपूर्वकं करोति इति एवं अध्येति इत्यस्यापि विशिष्टं रूपं स्मरण रूपं ज्ञानं करोति इत्यत्र कश्चन विशिष्टः अर्थः भवति तत्र अधेः यस्य उपरि भावः इत्यस्य कथनेन प्रतीयते एवं भूतः कश्चन विचारः अद्य कृतः अग्रेपि यत्र भूयान् विचारः वर्तते तस्य विषये अग्रे पुनः चिन्तयामः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।